faccio? फलाभावेन इति ततः परस्य विभक्ते अवेदाप्सुपः इति प्लुत्वेन तत्रांग संज्ञा निमित्तस्य कस्यचित् कार्यस्य प्रवृत्तेरित्यर्थः। मूले तदुदाहरणमिति अव्ययमात्रोदाहरणम् इति न्यायेन इति सर्वे सर्वपदादेशाः दाक्षीपुत्रस्य पाणिने एकदेश विकारे हि नित्यत्वं नोपपद्यते। सर्वपरितत्व घयर्थे का सर्वशब्द सवैव का अर्थ निवाची न तो पद बहुत्वे पद शब्दों ही अर्थवत् परस्तथा सर्वे आदेशा अर्थवत् आदेशा इति। ततस्य शब्द नित्यत्वोपपत्तये प्रस्तुत्वा इत्यस्य प्रस्तुत्य इत्ययमादेशः प्रस्तुत्वा इति प्रयोक्तव्ये प्रस्तुत इति प्रयोक्तव्यमिति यावत् तेन शब्दान्तरतया प्रयोग साधुता मात्र विधान न शब्द नित्यत्व हानि। तथा तत्र प्रश्न इति अनित्य वक्तव्य प्रश्न इति ऋणत्वं प्राप्तमिति अस्मिन् विषये अनिल ते वक्तव्ये अनलविधाविति ग्रहणं किमर्थमित्यस्य चतुर्विध विभक्ति अर्थस्य लाभाय विधिग्रहण विशेष मनलविधाविति तदुत्तरम्। और न तो प्राप्ति है तो विरोहस्कर्णे त्यत्रेण तत्येति शेख अयं भाव विसर्गस्य सकारे कृते स्वतोड़ भिन्नत्वात् अर्भिन्न व्यवायने निषेधात् कथम उत्तम इति। धातु अतिश्यमानेति अतिदृश्य मानेति अतिदृश्यमान धर्म अर्थम तद्भिन्न स्वास्थ्य धर्म अर्भिन्न धर्म तत्प्रयुक्त कार्य नत्व निषेध तद्भाव स्यार्थात नत्व स्यातिदेश स्वभाव सिद्धत्वात् सामान्यातिदेशे विशेषानतिदेश इति परिभाषा यात्र स्थानवत् सूत्रेण हल्त्व सेवातिदेशो भविष्यति न तु वत्वस्य अतः यद्यपि वत्वमिति इदमाकूतम्। यद्यपि वत्वम अल्त्वाद्यपेक्षया विशेष धर्म तथापि स्थानवैत्यस्यावृत्तो उकारः बकारवत् अस्मिन् वाक्ये उत्तरे धर्म वत्वमुत्वं च उत्त्वापेक्षया वत्वे विशेष धर्मता नास्ति। सूत्र क्लिप्तेति यत्र अस्थान वैत्यस्यानुवृत्ति भवति तत्र स्थान्यादेश भावमादायैव अस्थानितावच्छेदकं मत्वम् आदेशतावच्छेदकत्वम् उत्त्वम्। सूत्रं तु विस्तृतं विद्यते तथा च मनोरमा हसि च इत्युत्त्वं न अलच्येह स्थान्यवयव एव गृह्यते तेन रामाय इत्यादौ सुपि च इति दीर्घः सिद्धः। तद्विधो हि ययादित्वमाश्रितं यश्चा देशावयवो न तु स्थान्यवयव इति तैतत् सकलमभिप्रेत्याह न तु अस्थान्यलाश्रय इति आश्रयणं चेह यथा कथञ्चित् न तु प्राधान्ये वै प्रधान्ये नैवेत्याग्रहः तेन प्रपठ्येत्यत्र बलादिलक्षण इण तन्निखेदादिति स्थानवत्व निखेधा द्वितीयर्थः। अत्र सदरत्नः क इष्टः इति यद्यपीदं रूपमुत्वे गुणे वादिशे च पाक्षिकलोपेन सिद्ध्यति तथापि पक्ष क विष्ट इति स्यात् कष्ट चेक्षते भाव स्थान वयवेति उपलक्षण में तत्स्थान रूपोपीति बोधव्यम बोध्यम। अतएव आदेशिन्यलाश्रियमाणे प्रतिषेध इति भाष्ये उक्तम् न तु स्थान वयवेति अतः प्रत्ययत्वं स्थानवत्वेन भवत्येवेति भावः। आग्रहित्यादो ग्रहोलिति
इत्यनेन एव दीर्घविधानां नालत्वेन तस्य स्थाने नेति तद्वृत्तित्वाश्रयस्य शिचोल्लोपस्य सिद्धेति बोद्धव्यं यथा कथञ्चिति व्याख्यानिति व्याख्यानादिति इति भावो गम्यते। अत्र स्थान निराश्रय स्थान वैवेति अलवृत्ति धर्म निमित्त के विधो न स्थान वैत्यर्थे कृते रामाय इत्यत्र दोष अत्रालपदेनादेशा वैवो जकारो गृह्यते तद्वृत्ति धर्म जयत्वं तन्निमित्त को विधि दीर्घ विधि तस्मिन् कर्तव्ये स्थाने बद्भाव निषेधात् सुप्त्वाभावेन दीर्घानुपत्तेरतोल्पदेन स्थान्यवयवोल् ग्राह्यस्तथा च स्थान्यवयवाल वृत्तिधर्मनिमित्ति च विधौ नो स्थानवत् इत्यर्थेन नो दोषः न च प्रपठ्ये इत्यत्र विरागमस्य बलादित्वनिमित्तकत्वात् बलत्वनिमित्तक त्वाभावेन निषेधा प्राप्त्या स्थानिबद्भावेन बलाद्यार्धधातुकत्वादित्यस्यादिति वाच्यं घटितत्वनिवेशे न दोषात् तथा च स्थान्यवयवाल् वृत्तिधर्म स्थान्यवयवाल् वृत्तिधर्म घटित धर्मनिमित्तके विधौ न स्थान वैत्यर्थो जातः न च रामाय इत्यत्र स्थान वैवो लेकारस्तदवृत्तिधर्म सुप्त्वम् अतद्घटितधर्म यजादिसुप्त्वम् तन्निमित्त दीर्घ विधो स्थानवत्व निषेधात् सुपि चेत् दीर्घो नो स्यादिति वाच्यम् अलवृत्तिधर्मे मात्र अलमात्रवृत्तित्व विशेषणदाने सुप्तस्य अलमात्रवृत्तित्वाभावेन दोषात् तथा च स्थान वयवाल वृत्ति अलमात्र वृत्ति धर्म घटित धर्म निमित्त के विधो न स्थान वदित्यर्थः इत्यर्थो जायते। तथा च न च बभूव न च बहुविथ इत्यत्र शिववृत्तेरार्धातुकत्वस्य थलि अतिदेशो न स्यात् स्थान्यवयवाल् सिपः सकारः तद्वृत्तिधर्मः बलत्वं तद्घटितधर्मः बलादि आर्धातुकत्वं तन्निमित्तके इदविधौ स्थानित्वनिषेधादिति वाच्यम् अलमात्र वृत्तिधर्म आदेशावयवाल् अवृत्तित्वनिवेशे न दोषात् तथा च स्थान्यवयवाल्वृत्ति अलमात्रवृत्ति आदेशा वयवालवृत्ति धर्म घटित धर्म निमित्त के विधो न स्थानवत् इत्यर्थः न च बहुवतु इत्यत्र बलत्वास्यादेशा वयव तकार सकार वृत्तित्वात् स्थानवत् निषेधा प्राप्त्या बलाद्यार्धातुकत्वादि देशे नेट् स्यादिति वाच्यम् आदेशात् द्यालवृत्तित्वनिवेशेन दोषात् बलत्वस्य चादेशाद्यलङ्कारा वृत्तित्वात् तथा च स्थान्यवयवालवृत्ति अलमात्रवृत्ति आदेशाद्यलवृत्तिधर्मघटित धर्मनिमित्तके विधो नो स्थानवत् न च कः इत्यत्र हलन्तत्वादिदेशेन सुलोपः स्यात् हलत्वस्यादेशाद्यलकारवृत्तित्वेन स्थानवत्वनिषेधा प्राप्तेरिति वाच्यम् अदृश्यमानयोल्मात्रवृत्तिधर्मघटितधर्मः तन्निमित्तके विधो न स्थानवत् इत्यर्थे नादोषात् इति प्राचीनानां मतं श्वः नवीनानां मतं पठिष्यामि।